मित्राणि नमस्काराः। व्याकरणे तद्धितप्रत्ययाः इत्यस्मिन् विषये अस्मिन् पाठे भवतां स्वागतम्। अद्य वयं यस्मिन् विषये विचारं विधास्यामः स विषयः अस्ति तद्धितप्रत्ययपरिचयः। तद्धितेषु त्व तल् प्रत्ययपरिचयः। प्रत्ययौ इमौ कस्मिन् अर्थे भवतः। अनयोः प्रत्यययोः प्रकृतिः का वर्तते। त्वप्रत्ययान्तानि तल् प्रत्ययान्तानि च रूपाणि कीदृशानि भवन्ति। अनयोः प्रत्यययोः अर्थे अन्येपि केचन प्रत्ययाः भवन्ति। एतेषु विषयेषु अस्माभिः विस्तरेण विचारो विधास्यते। आगच्छन्तु प्रथमं त्वतल् प्रत्यययोः परिचयं गृह्णीमः। इतः पूर्वस्मिन् पाठे तद्धितप्रत्ययानां विषये अस्माभिः परिचर्चा कृता। तत्र उक्तं यत् तद्धिताः इति सूत्राधिकारे विहिताः चतुर्थपञ्चमाध्याययोः अण् ऐ ईय ठक् ठञ् फीय फक् मतुप् इनि प्रभृतयः ये प्रत्ययाः सन्ति ते तद्धितसंज्ञकाः सन्ति। एतेषु एव तद्धितेषु प्रत्ययेषु एतौ विचारणीयौ त्वतलौ प्रत्ययौ अपि भवतः। इदानीं विचारणीयं यत् इमौ त्वतलौ प्रत्ययौ कस्मिन् अर्थे भवतः। विधायकं सूत्रं वर्तते तस्य भावस्त्वतलौ इति। अनेन सूत्रेण त्वतलौ प्रत्ययौ षष्ठ्यन्तात् प्रातिपदिकात् भावे अर्थे विहितौ। इदानीम् अत्र भावपदार्थः विचारणीयः। भावपदार्थः कः? भावशब्दस्य अर्थाः अनेके सन्ति। लोके तावत् भावशब्दस्य अभिप्रायः अर्थो भवति। यथा वयं किञ्चित् उक्त्वा अन्ते वदामः इति मदीयो भावः, अर्थात् अयम् अभिप्रायः। किञ्च लोके विचारे अर्थे अपि दृश्यते अयं भावशब्दः। तद् यथा मे मनसि एवं विधाः भावाः, अर्थात् एतादृशाः विचाराः आगच्छन्ति इति व्यवहारो दृश्यते। व्याकरणशास्त्रेपि भावशब्दस्य धात्वर्थे प्रधानीभूते व्यापारे अर्थे व्यवहारो दृष्टः। लः कर्मणि च भावे चाकर्मकेभ्यः भावे इत्यादि सूत्रेषु तथैव प्रयोगदर्शनात्। किन्तु तस्य भावस्त्वतलौ इति सूत्रे यः भावशब्दः सः उपर्युक्तेषु तेषु अर्थेषु प्रयुक्तो नास्ति। तर्हि अत्र भावशब्दस्य अर्थः कः इति जिज्ञासा उत्पद्यते। तस्याः समाधानाय सिद्धान्तकौमुदी कृता श्रीमद्भट्टोजीदीक्षितेन अस्मिन्नेव सूत्रे उक्तं प्रकृतिजन्यबोधे प्रकारो भावः। अस्य भट्टोजीदीक्षितवचनस्य अयम् अभिप्रायो वर्तते यत् त्वतलौ प्रत्ययौ यस्मात् प्रातिपदिकात् उत्पद्यते तत् प्रातिपदिकं भवति अनयोः प्रत्यययोः प्रकृतिः। तस्य प्रकृतिभूतप्रातिपदिकस्य योऽर्थः अर्थात् जातिविशिष्टा व्यक्तिः तस्मिन् अर्थबोधे व्यक्तिं प्रति विशेषणतया भासमानं यद् जात्यादिकम् अर्थात् धर्मविशेषः स एव अत्र भावशब्देन विवक्षितः। तद् यथा गोशब्दस्य गोत्वजातिविशिष्टायां गोव्यक्तौ शक्तिः वर्तते। यतो हि गोत्वं विहाय केवलं व्यक्तौ शक्तिस्वीकारे अनन्तानां तासां व्यक्तीनां युगपत् उपस्थितिः न संभवति। अतः सर्वासु गोव्यक्तिषु अनुगतं तथा तदितरव्यक्तिभ्यो व्यावृत्तं यत् शक्यतावच्छेदकं गोत्वं धर्मविशेषः तत् पुरस्कृत्यैव गोशब्दः प्रवर्तते इति सिद्धान्तो वर्तते। इदं शब्दप्रवृत्तिनिमित्तं शक्यतावच्छेदकम् अर्थात् शक्यार्थे विशेषणीभूतं गोत्वादिकम् एव अत्र भावशब्देन विवक्षितम् इति भट्टोजीदीक्षितवचनस्य अभिप्रायः वर्तते। इदानीं विचारणीयम् अनयोः प्रत्यययोः प्रकृतिः का वर्तते इति।
यतो हि ज्ञाप्रातिपदिकात् इति सूत्राधिकारे सर्वेपि तद्धित प्रत्ययाः समर्थविभक्त्यन्तात् प्रातिपदिकात् विहिताः। त्वतलौ अपि तद्धितौ स्तः। अतः तस्य भावस्त्वतलौ इति सूत्रेण षष्ठ्यन्तात् प्रातिपदिकात् एतौ प्रत्ययौ विहितौ स्तः। तस्मात् षष्ठ्यन्तं प्रातिपदिकम् एव अनयोः प्रत्यययोः प्रकृतिः वर्तते। इदानीं त्वप्रत्ययान्तानि तल् प्रत्ययान्तानि च रूपाणि कथं सिद्ध्यन्ति इति ज्ञातव्यं। तत्र त्वप्रत्यये कश्चन अनुबन्धो नास्ति, अतः अत्र कस्यापि वर्णस्य इत्संज्ञा अथ च लोपो न भवति। प्रातिपदिकस्य अग्रे त्वप्रत्यययोगे त्वप्रत्ययान्तं रूपं सिद्ध्यति। तस्य तद्धितान्तत्वात् प्रातिपदिकसंज्ञा भवति। तस्मात् सुप् उत्पद्यते। सर्वासु विभक्तिषु तस्य रूपाणि प्रचलन्ति। त्वान्तं क्लिबम् इति वचनात् त्वप्रत्ययान्तं नपुंसकलिङ्गे एव प्रयुज्यते। तल् प्रत्यये तु लकारस्य इत्संज्ञा भवति, लोपो भवति। तत्र त इति शिष्यते। तलन्तं स्त्रियाम् इति सूत्रानुसारं तल् प्रत्ययान्तं स्त्रीलिङ्गे एव प्रयुज्यते। अतः स्त्रीत्वे द्योत्ये तत्र टाप् प्रत्ययो भवति, अजाद्यतश्टाप् इति सूत्रेण। तत्र आकारः शिष्यते, तस्य च त प्रत्ययाकारेण सह दीर्घो भवति, तथा च रूपं सिद्ध्यति। एवं च उदाहरणानि द्रष्टव्यानि। गोशब्दात् त्वप्रत्यये नपुंसकलिङ्गे गोत्वम् इति रूपं, तलि प्रत्यये स्त्रीलिङ्गे गोता इति रूपम्। एवं नरशब्दात् त्वप्रत्यये नरत्वं, तल् प्रत्यये नरता। मानवशब्दात् त्वप्रत्यये मानवत्वं, तलि प्रत्यये मानवता। सज्जनशब्दात् त्वप्रत्यये सज्जनत्वं, तल् प्रत्यये सज्जनता। दुर्जनशब्दात् त्वप्रत्यये दुर्जनत्वं, तल् प्रत्यये दुर्जनता। पशुशब्दात् त्वप्रत्यये पशुत्वं, तल् प्रत्यये पशुता। गुरुशब्दात् त्वप्रत्यये गुरुत्वं, तल् प्रत्यये गुरुता। लघुशब्दात् त्वप्रत्यये लघुत्वं, तल् शब्दाच्च लघुता इति रूपं भवति। एवं क्रूरशब्दात् त्वप्रत्यये क्रूरत्वं, तल् प्रत्यये क्रूरता। वीरशब्दात् त्वप्रत्यये वीरत्वं, तल् प्रत्यये वीरता। धीरशब्दात् त्वप्रत्यये धीरत्वं, तल् प्रत्यये धीरता। शूरशब्दात् त्वप्रत्यये शूरत्वं, तल् प्रत्यये शूरता। विभुशब्दात् त्वप्रत्यये विभुत्वं, तल् प्रत्यये विभुता। प्रभुशब्दात् त्वप्रत्यये प्रभुत्वं, तल् प्रत्यये प्रभुता। विद्वत्शब्दात् त्वप्रत्यये विद्वत्वं, तल् प्रत्यये विद्वत्ता। विप्रशब्दात् त्वप्रत्यये विप्रत्वं, तल् प्रत्यये विप्रता। एवं विधानि रूपाणि भवन्ति। निजशब्दात् त्वे निजत्वं, तलि निजता इति रूपं। शुक्लशब्दात् त्वे शुक्लत्वं, तलि शुक्लता। कृष्णशब्दात् त्वे कृष्णत्वं, तलि कृष्णता। सच्चरित्रशब्दात् त्वे सच्चरित्रत्वं, तलि सच्चरित्रता। शुचिशब्दात् त्वे शुचित्वं, तलि शुचिता। शिशुशब्दात् त्वे शिशुत्वं, तलि शिशुता। वृद्धशब्दात् त्वे वृद्धत्वं, तलि वृद्धता इति रूपं भवति। इदानीं त्वतलोः प्रत्यययोः अर्थे अन्येपि ये अतिप्रसिद्धाः प्रत्ययाः सन्ति ते उदाहरणरूपेण प्रदर्श्यन्ते। त्वतल्भ्यां सह इमनिच् प्रत्ययो भवति। अयं प्रत्ययः पृथु, मृदु, महत्, पटु, तनु, लघु, बहु, साधु, आशु, उरु, गुरु, बहुल, खंड, बाल, वत्स, मंद, स्वादु, ह्रस्व, दीर्घ, प्रिय, ऋणिजु, क्षिप्र, क्षुद्र, अणु इत्यादिभ्यः पृथ्वादिगण पठितेभ्यः त्वतल् प्रत्ययाभ्यां सहैव इमनिच् प्रत्ययोऽपि भवति। सूत्रं वर्तते पृथ्वादिभ्यः इमनिज् वा। इमनिचि अनुबन्धलोपे इमन् इति शिष्यते। इमनिच् प्रत्ययान्तस्य प्रयोगः पुल्लिङ्गे एव भवति। त्वतल् इमनिच् भी सह अण् प्रत्ययोऽपि भवति। ये शब्दाः इगन्ताः लघुपूर्वाश्च सन्ति, यथा पृथ्वादिगणे एव पृथु, मृदु, पटु प्रभृतयः शब्दाः सन्ति। अन्ये पृथ्वादिगण बहिर्भूताः ये शुचि, मुनि प्रभृतयः शब्दाः सन्ति, तेपि इगन्ताः लघुपूर्वाश्च सन्ति।
तेभ्यः शब्देभ्यः अण प्रत्ययोपि भवति इगन्ताच्च लघुपूर्वात् इति सूत्रेण। अणि नकारस्य इत्संज्ञायां लोपे कृते अ इति शिष्यते। णित्वात् आदेः अचो वृद्धिर्भवति। अन्त्यस्य उकारस्य गुणः ओकारो भवति। ओकारस्य च अणिपरे अवादेशो भवति। अणप्रत्ययान्तं नपुंसकलिङ्गे प्रयुज्यते। कानिचन उदाहरणानि अत्र प्रदर्श्यन्ते। यथा पृथुशब्दात् त्वे तलि इमनिचि अणि च क्रमशः पृथुत्वं पृथुता प्रथिमा पार्थवम् इति रूपाणि भवन्ति। अत्र इमनिचि परे ऋकारस्य रेफः आदेशो भवति। एवं मृदुशब्दात् त्वे तलि इमनिचि अणि च क्रमशः मृदुत्वं मृदुता मृदिमा मार्दवम् इति रूपाणि भवन्ति। अत्रापि इमनिचि परे ऋकारस्य रेफो भवति। पटुशब्दात् त्वे तलि इमनिचि अणि च क्रमशः पटुत्वं पटुता पटिमा पाटवम् इति रूपाणि भवन्ति। अत्रापि इमनिचि पटुशब्दस्य उकारस्य लोपो भवति। लघुशब्दात् त्वे तलि इमनिचि अणि क्रमशः लघुत्वं लघुता लघिमा लाघवम् इति रूपाणि भवन्ति। अत्रापि इमनिचि परे उकारस्य लोपो भवति। गुरुशब्दात् त्वे तलि इमनिचि अणि क्रमशः गुरुत्वं गुरुता गरिमा गौरवम् इति रूपाणि भवन्ति। अत्र इमनिचि परे गुरुस्थाने गर् इति आदेशो भवति। उरुशब्दात् त्वे तलि इमनिचि अणि च क्रमशः उरुत्वं उरुता वरिमा औरवम् इति रूपाणि भवन्ति। अत्र इमनिचि उरुस्थाने वर इति आदेशो भवति। एवं अणुशब्दात् त्वे तलि इमनिचि अणि च अणुत्वं अणुता अणिमा आणवम् इति रूपाणि भवन्ति। इमनिचि उकारलोपो भवति। ऋजुशब्दात् त्वे तलि इमनिचि अणि क्रमशः ऋजुत्वं ऋजुता ऋजिमा आर्जवम् इति रूपाणि भवन्ति। इमनिचि उकारलोपो भवति। महत्शब्दात् त्वे तलि इमनिचि च महत्वं महत्ता महिमा इति रूपाणि भवन्ति। अत्र इमनिचि महत्शब्दस्य अत् इत्यस्य टेर् लोपो भवति। शुचिशब्दात् त्वे तलि अणि च शुचित्वं शुचिता शौचम् इति रूपाणि भवन्ति। अणि आदिवृद्धिर्भवति। शुचिशब्दः पृथ्वादिगण पठितो नास्ति, अतः पृथ्वादित्वाभावात् अत्र इमनिच् न भवति। एवं मुनिशब्दात् त्वे तलि अणि च क्रमशः मुनित्वं मुनिता मौनम् इति रूपं भवति। अत्रापि अणि आदिवृद्धिर्भवति। ऋषिशब्दात् त्वे तलि अणि च क्रमशः ऋषित्वं ऋषिता आर्षम् इति रूपाणि भवन्ति। अत्रापि अणि आदिवृद्धिर्भवति ऋकारस्य आर्। एतौ मुनि ऋषि शब्दौ अपि पृथ्वादिगणे पठितौ न स्तः, अतः आभ्याम् अपि इमनिच् प्रत्ययो न भवति। केचन शब्दाः सन्ति येभ्यः त्वतल्भ्यां सह इमनिच् श्यञ् च प्रत्ययो भवतः। ते सन्ति वर्णवाचकाः शुक्लकृष्णादयः। दृढादिगण पठिताश्च अर्थात् दृढ बृढ परिबृढ भृश कृश वक्र शुक्र चुक्र आम्र कृष्ट लवण ताम्र शीत उष्ण जड बधिर पंडित मधुर मूर्ख मूक स्थिर इत्यादयः शब्दाः। एभ्यः त्वतल्भ्यां सहैव इमनिच् श्यञ् च प्रत्ययो भवतः। विधायकं सूत्रं वर्तते वर्णदृढादिभ्यः श्यञ् च इति। श्यञ् षकारः ञकारश्च इतौ स्तः, अतो लुप्यते य इति शिष्यते। ञित्वात् आदेरचो वृद्धिर्भवति। श्यञन्तं नपुंसकलिङ्गे प्रयुज्यते। कानिचन उदाहरणानि अत्र प्रदर्श्यन्ते। यथा शुक्लशब्दात् त्वे तलि इमनिचि श्यञ् च क्रमशः शुक्लत्वं शुक्लता शुक्लिमा शौक्ल्यम् इति रूपाणि भवन्ति। अत्र श्यञ् आदिवृद्धिः उकारस्य औकारो भवति। कृष्णशब्दात् त्वे तलि इमनिचि श्यञ् च क्रमशः कृष्णत्वं कृष्णता कृष्णिमा कार्ष्ण्यम् इति रूपाणि भवन्ति। अत्र श्यञ् आदिवृद्धिः ऋकारस्य आर् भवति। नीलशब्दात् त्वे तलि इमनिचि श्यञ् च नीलत्वं नीलता नीलिमा नैल्यम् इति रूपाणि भवन्ति।
अत्रापि श्ञै आदिवृद्धिः ईकारस्य ऐकारो भवति। दृढशब्दात् त्वे तलि इम्निचि श्ञै च दृढत्वं दृढता द्रढिमा दार्ढ्यम् इति रूपाणि भवन्ति। अत्रापि इम्निचि रडिकारस्य रेफो भवति, श्ञै रडिकारस्य वृद्धिः आर् आदेशो भवति। एवं कृशशब्दात् त्वे तलि इम्निचि श्ञै च कृशत्वं कृशता क्रशिमा कारश्यम् इति क्रमशो रूपाणि भवन्ति। अत्र इम्निचि ऋडिकारस्य रेफो भवति, श्ञै च ऋडिकारस्य वृद्धिः आर् आदेशो भवति। एवं लवणशब्दात् त्वे तलि इम्निचि श्ञै च लवणत्वं लवणता लवणिमा लावण्यम् इति रूपाणि भवन्ति। श्ञै आदिवृद्धिः आकारस्य आकारो भवति। शीतशब्दात् त्वे तलि इम्निचि श्ञै च क्रमशः शीतत्वं शीतता शीतिमा शैत्यम् इति रूपाणि भवन्ति। अत्रापि श्ञै आदिवृद्धिः ईकारस्य ऐकारो भवति। पंडितशब्दात् त्वे तलि इम्निचि श्ञै च क्रमशः पंडितत्वं पंडितता पंडितिमा पाण्डित्यम् इति रूपाणि भवन्ति। अत्र श्ञै आदिवृद्धिः अकारस्य आकारो भवति। मधुरशब्दात् त्वे तलि इम्निचि श्ञै च क्रमशः मधुरत्वं मधुरता मधुरिमा माधुर्यम् इति रूपाणि भवन्ति। अत्र श्ञै आदिवृद्धिः अकारस्य आकारो भवति। स्थिरशब्दात् त्वे तलि इम्निचि श्ञै च क्रमशः स्थिरत्वं स्थिरता स्थेमा स्थैर्यम् इति रूपाणि भवन्ति। अत्र इम्निचि परे स्थिरस्य स्थ आदेशो भवति, श्ञै च इकारस्य वृद्धिः ऐकारो भवति। त्वतल्भ्यां सहैव श्ञै अयं श्ञै च भावे अर्थे कर्मणि च अर्थे उभयोः अर्थयोः भवति। केभ्यः इति चेत् गुणवाचक प्रातिपदिकेभ्यो ब्राह्मणादिभ्यश्च अर्थात ब्राह्मण वाडव मानव चोर धूर्त एक भाव द्विभाव संवादिन बहुभाषिन समस्थ विषमस्थ अनीश्वर कुशल चपल निपुण पिशुन बालिश अलस कापुरुष राजन अधिपति दायाद विषम निपात इत्यादिभ्यः शब्देभ्यः त्वतल्भ्यां सहैव श्ञै प्रत्ययोऽपि भवति। किंच श्ञै प्रत्ययो यथा भावे अर्थे भवति तथैव कर्मणि अर्थेऽपि भवति। सूत्रं वर्तते गुणवचन ब्राह्मणादिभ्यः कर्मणि च इति। उदाहरणानि सन्ति। जडशब्दात् त्वे तलि श्ञै च क्रमशः जडत्वं जडता जाड्यम् इति रूपाणि, श्ञै अकारस्य वृद्धिः आकारः। मूढशब्दात् त्वे तलि श्ञै च मूढत्वं मूढता मौढ्यम् इति रूपाणि, श्ञै अकारस्य वृद्धिः श्ञै ऊकारस्य वृद्धिः औकारः। उदारशब्दात् त्वे तलि श्ञै च उदारत्वं उदारता औदार्यम् इति रूपाणि, श्ञै उकारस्य वृद्धिः औकारः। ब्राह्मणशब्दात् त्वे तलि श्ञै च ब्राह्मणत्वं ब्राह्मणता ब्राह्मण्यम् इति रूपाणि। चोरशब्दात् त्वे तलि श्ञै च चोरत्वं चोरता चौर्यम् इति रूपाणि। अत्र श्ञै ओकारस्य वृद्धिः औकारो भवति। एवं कुशलशब्दात् त्वे तलि श्ञै च कुशलत्वं कुशलता कौशल्यम् इति रूपाणि भवन्ति। अत्र श्ञै उकारस्य वृद्धिः औकारो भवति। निपुणशब्दात् त्वे तलि श्ञै क्रमशः निपुणत्वं निपुणता नैपुण्यम् इति रूपाणि, श्ञै इकारस्य वृद्धिः औकारः। अलसशब्दात् त्वे तलि श्ञै क्रमशः अलसत्वं अलसता आलस्यम् इति रूपाणि, श्ञै अकारस्य वृद्धिः आकारः। अधिपतिशब्दात् त्वे तलि श्ञै अधिपतित्वं अधिपतिता आधिपत्यम् इति रूपाणि, श्ञै अकारस्य वृद्धिः आकारो भवति। त्वतल्भ्यां सहैव अण् प्रत्ययोऽपि भवति केभ्यश्चित् शब्देभ्यः। केभ्यश्चेत् हायनान्त शब्देभ्यः युवादिभ्यश्च अर्थात युवन स्थविर होत्री यजमान कुशल चपल निपुण पिशुन इत्यादिभ्यः त्वतल्भ्यां सहैव अण् प्रत्ययोऽपि भवति। अण् प्रत्ययश्च भावे अर्थे अपि कर्मणि अर्थे च भवति।
हायनान्त युवादिभ्योण् इति सूत्रेण। अण्णन्तम् अपि नपुंसकलिङ्गे भवति। तद्यथा द्विहायन शब्दात् त्वे तलि अणि क्रमशः द्विहायनत्वं द्विहायनता द्वैहायनम् इति रूपम्। अत्र अणि आदिवृद्धिः इकारस्य ऐकारः। एवं युवन शब्दात् त्वे तलि अणि युवत्वं युवता यौवनम् इति रूपाणि। अत्र त्वे तलि च युवन शब्दस्य नकारलोपः, अणि आदिवृद्धिः उकारस्य औकारः। स्थविर शब्दात् त्वे तलि अणि च स्थविरत्वं स्थविरता स्थाविरम् इति रूपाणि। अत्र अणि आदिवृद्धिः अकारस्य आकारः। कुशल शब्दात् त्वे तलि अणि क्रमशः कुशलत्वं कुशलता कौशलम् इति रूपाणि भवन्ति। अत्र अणि आदिवृद्धिः उकारस्य औकारो भवति। एवं चपल शब्दात् त्वे तलि अणि चपलत्वं चपलता चापलम् इति रूपाणि भवन्ति। अत्र अणि आदिवृद्धिः अकारस्य आकारः। निपुण शब्दात् त्वे तलि अणि निपुणत्वं निपुणता नैपुणम् इति रूपाणि भवन्ति। अत्र अणि आदिवृद्धिः इकारस्य ऐकारः। पिशुन शब्दात् त्वे तलि अणि क्रमशः पिशुनत्वं पिशुनता पैशुनम् इति रूपाणि भवन्ति। अत्र अणि आदिवृद्धिः इकारस्य ऐकारो भवति। अत्र विशेषरूपेण ज्ञातव्यं यत् कुशल चपल निपुण पिशुन कुतूहल क्षेत्रज्ञ एते शब्दाः युवादिषु ब्राह्मणादिषु च पठ्यन्ते। अतः युवादित्वात् अण् प्रत्ययोऽपि भवति, ब्राह्मणादित्वात् च श्ञै प्रत्ययोऽपि भवति। केचन अन्येपि प्रत्ययाः त्वतलोः प्रत्यययोः अर्थे सन्ति ये अवश्यं ज्ञातव्याः। तद्यथा स्तेनाद् यन्नलोपश्च इति सूत्रेण स्तेन शब्दात् यत् प्रत्ययो भवति स्तेन शब्दस्य नकार लोपश्च भवति। एवं सखी शब्दात् य प्रत्ययो भवति सख्युर्यः इति सूत्रेण। तथैव कपि ज्ञाति शब्दाभ्यां ढक् प्रत्ययो भवति कपि ज्ञात्योर्ढक् इति सूत्रेण। पत्यन्त शब्देभ्यः पुरोहितादिभ्यश्च यक् प्रत्ययो भवति पत्यन्त पुरोहितादिभ्यो यक् इति सूत्रेण। तथैव प्राणिजातिवाचिभ्यः वयोवाचिभ्यः उद्गात्रादिभ्यश्च अय प्रत्ययो भवति प्राणभृज्जाति वयो वचनोद्गात्रादिभ्योऽय इति सूत्रेण। कानिचन उदाहरणानि अत्र प्रदीयन्ते। स्तेन शब्दात् त्वे तलि यति च क्रमशः स्तेनत्वं स्तेनता स्तेयम् इति रूपाणि भवन्ति। अत्र यति प्रत्यये परे न इति लोपो भवति। सखी शब्दात् त्वे तलि य प्रत्यये च क्रमशः सखित्वं सखिता सख्यम् इति रूपाणि भवन्ति। अत्र य प्रत्यये परे इकार लोपो भवति। कपि शब्दात् त्वे तलि ढकि च कपित्वं कपिता कापेयम् इति रूपाणि। अत्र ढस्य एय आदेशो भवति। ढकः कित्वात् आदिवृद्धिर्भवति अकारस्य आकारः। ज्ञाति शब्दात् त्वे तलि ढकि च क्रमशः ज्ञातित्वं ज्ञातिता ज्ञातेयम् इति भवति। ढस्य ए आदेशो भवति। सेनापति शब्दात् त्वे तलि यकि च सेनापतित्वं सेनापतिता सैनापत्यम् इति रूपाणि भवन्ति। अत्रापि यकि सेनापति शब्दस्य इकार लोपो भवति। आदिवृद्धिश्च एकारस्य ऐकारो भवति। एवं कुलपति शब्दात् त्वे तलि यकि च क्रमशः कुलपतित्वं कुलपतिता कौलपत्यम् इति रूपाणि भवन्ति। यकि इकारलोपः आदिवृद्धिः उकारस्य औकारो भवति। पुरोहित शब्दात् त्वे तलि यकि च क्रमशः पुरोहितत्वं पुरोहितता पौरोहित्यम् इति रूपाणि भवन्ति। अत्रापि यकि अकारलोपः आदिवृद्धिः उकारस्य औकारो भवति। राजन शब्दात् त्वे तलि यकि च राजत्वं राजता राज्यम् इति रूपाणि भवन्ति। अत्र त्वे तलि च नकार लोपो भवति। यकि अन् इति टिलोपो भवति। अश्वशब्दात् त्वे तलि अहि च अश्वत्वम् अश्वता आश्वम् इति रूपाणि भवन्ति। अत्र अहि परे आदिवृद्धिः अकारस्य आकारो भवति। उष्ट्र शब्दात् त्वे तलि अहि च उष्ट्रत्वम् उष्ट्रता औष्ट्रम् इति रूपाणि भवन्ति। अत्र अहि परे आदिवृद्धिः उकारस्य औकारो भवति। कुमार शब्दात् त्वे तलि अहि च कुमारत्वं कुमारता कौमारम्
इति रूपाणि भवन्ति। अत्र ऐ प्रत्यये परे आदिवृद्धिः उकारस्य औकारो भवति। एवं किशोरशब्दात् त्वे तलि ऐ किशोरत्वं किशोरता कैशोरम् इति रूपाणि। अत्र ऐ आदिवृद्धिः इकारस्य ऐकारो भवति। उद्गात्रिशब्दात् त्वे तलि ऐ क्रमशः उद्गात्रित्वम् उद्गात्रिता औद्गात्रम् इति रूपाणि भवन्ति। अत्र ऐ आदिवृद्धिः उकारस्य औकारः। सुष्ठुशब्दात् त्वे तलि ऐ क्रमशः सुष्ठुत्वं सुष्ठुता सौष्ठवम् इति रूपाणि भवन्ति। अत्रापि ऐ आदिवृद्धिर्भवति। मित्राणि, एवं प्रकारेण अस्माभिरवगतं यत् त्वतलौ प्रत्ययौ कस्मिन् अर्थे कस्माच्च शब्दात् भवतः इति। भावशब्दस्य अर्थोपि प्रकरणानुसारम् अस्माभिः यथेष्टं विवृतः। भावे अर्थे त्वतलौ प्रत्ययौ भवतः। भावश्च न अभिप्रायः नापि विचारः नापि धात्वर्थ प्रधानीभूतो व्यापारः, किन्तु अत्र भावशब्देन प्रकृतिजन्यबोधे यः प्रकारीभूतः अर्थः सः गृह्यते जात्यादिकम् इति अस्माभिर्ज्ञातम्। त्वतल् प्रत्ययोः यानि यानि रूपाणि भवन्ति तानि अपि उदाहरणस्वरूपेण प्रदर्शितानि। अनयोः प्रत्यययोः अर्थयोः अन्येपि ये ये प्रमुखाः प्रत्ययाः यथा श्ञै प्रत्ययः अण् प्रत्ययः अय् प्रत्ययश्च सन्ति तेपि सोदाहरणं प्रदर्शिताः। एतेषाम् आधारेण अस्माभिः अन्येभ्योऽपि शब्देभ्यः त्वतल् प्रत्ययान्तानाम् इम्निच् प्रत्ययान्तानां श्ञै अय् अण् प्रत्ययान्तानां च रूपाणां ज्ञानं कर्तुं सौकर्येण शक्यन्ते। एतावदेव अस्मिन् पाठे भवतु अत्रैव विरामः। पुनः अग्रिमे पाठे वयं मेलिष्यामः। भवतु। नमो नमः। धन्यवादाः।